ओम तच्चम जरावणीमहे गातुं विज्ञाय गातुमुद्गमतेः दैवे स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः गोत्वन्तिकाभेषं चिन्नोः अस्तुतवतेः संशदस्वतेः ओम शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राख्यस्तहस्रपात् तपोमिं विश्वधोरुत्वाः अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेतकं सर्वं तद्भूतं मिच्छभव्यं उदामृतस्तस्वेशानः हिरण्येनातिरोहरे एतावानस्त्रिमाः अधोऽध्यायाङ्गुच्छपुरुषः पादोऽस्य विश्वभूतानि विवादस्त्वं दिवेः विवादो त्वा उदे पुरुषः पादोऽस्येहावभात्नः ततोः विश्वञ्जक्रामत तासन्नानसेवेः तस्माद्दरारजायताः विधाजोतपुरुषः तजातो चरितदेः पश्चादुतोव्रः यत्पुरुषेण विशाः देवाः यज्ञन्मतन्वतः सहन्तो अस्त्रीराज्यं यज्मैज्मशरदविः तत्तास्यासंवरितयः विसप्तसमिदग्धः देवाः यज्ञन्तन्वानाः अबद्धं पुरुषं वशं तं यज्ञं रक्षन्नोः पुरुषं जातमुद्गतः तेन देवा इदन्ताः साध्यारुषैत्यये तस्मात् जिज्ञासृतः सामान्य दिग्निरेः चन्दाकुञ्ज दिग्निरे तस्मात् जायतः यत्पुरुषं जपदः कविधाज्यमकल्पेन् कमस्य तौ बाहु काभूरूपाधा उच्यतेः ब्राह्मणः स्तमकमासीत् बाहुराजन्निकृतः गौरवज्जागं जायताः चन्द्रमामनसोज्जातः चक्रसूर्यो अजायतः मगन्निन्द्रिशाग्निश्च प्राणाद्वादिर्जयतः नाभ्या आसिन्दरिक्षम् एतावज्जागं ज्योत्राहात् तदा लोकाग्नि अकल्प्यन् वेदाहमेदं ब्रह्महन्तम् आदित्यवन्नो स्वारेः सर्ववाणि रूपान्तरः नामानि किञ्चिदास्तेः धाता प्रस्तादमुजाजहार चक्रा प्रविद्वान् सहस्रः तमहिं